श्री तुम्मिदव तम्मिदव अध्यायम् उत्तरचरित्रः निशुम्भवध ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदान् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रमत्तां विकेशमनिशं वपुराश्रयामि ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो ऋषिरुवाचा चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः आजगाममहावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोऽग्रं मेघयोरिव वर्षतोः चिच्छेदास्तांश्चरांस्ताभ्या चण्डिकास्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौ घैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहन् देव्या वाहनमुत्तमं ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेदचर्म चाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च चर। शक्तिञ्चिक्षेपसोऽसुरः कामप्यस्य द्विधा चक्रे चक्रे नाभिमुखागतां कोपाद्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गं सोऽपि चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशु तमायांतं दैत्यपुङ्गवम् आहत्य देवी बाणोभैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां सरथस्तथात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याः शेषं भवनः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुःसहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवध विधायिन ततः सिंहो महानादैस्याजितेभ महामदैः पूरयामास दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादे प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रैषु शुम्भः कोपं परञ्जयौ दुरात्मं स्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यपि देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा ीवह्नि कूटा निरस्तामहोल्कया सिंहनादेन शुम्भस्य व्याप्तल्लोकत्रयान्तरम् निर्घातनिश्वनोघोरोर्जितवानवनीपते शुम्भमुक्तान् शरान् देवि शरान् चिच्छेदस्वशरैरुग्रैः शतशोथसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् सतताभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः जघानशरैर्देवी कालीं, केसरिणी तथा पुनश्च कृत्वा बाहूनामयुतम् धनुजेश्वरः चक्रायुधेन दितिजश्चा ततो भगवती क्रुद्धा दुर्गा दुर्गात्तिनाशिनि चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदा मादाय चण्डिकाम् अभ्यधावत वैहन्तुम् दैत्यसेनासमावृतः तस्यापत एवाशु चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तम् समायान्तन्निशुम्भमरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन् ूलेन शूलेन निःसृतोपरः महाबलो निष्क्रामतो देवी प्रहस्यस्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सावपतद्भुवि ततसिंहश्च खादोऽग्रन्दं स्ट्राक्षुण्णशिरोधरान् असुरांस्तां तथा काली शिवदूती दूति तथा परान् कौमारीश क्तिनिर्भिन्नाः केचिन्ने शुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराहीतुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवा कृताः वज्रेण चैन्द्रि हस्ताग्रविमुक्तेन तथा परे केचिद्विनेषु रसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ॐ श्रीमार्कण्डेयपुर वर्णिके मन्वन्तरे देवी माहात्म निशुम्भमोक्षो नाम